वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। ఓం నమో భగవత్యై పద్మాలయాయై నమో నమః. శుభోదయం. చక్కని శుభాన్ని కలిగించేటువంటి శోభకృన్నామ సంవత్సరం, ఉత్తరాయణం, శిశిర ఋతువు, ఫాల్గుణ మాసంలో చక్కగా కృష్ణపక్షం నడుస్తూ ఉండగా మొదటి రోజు ప్రతిపత్తిథితో కూడినటువంటి భౌమవారం, జయవారం అనబడేటువంటి మంగళవారం నాడు అదిగో హస్తా నక్షత్రంతో కూడినటువంటి చక్కని శుభ నక్షత్ర, శుభతిథి, శుభవార, శుభయోగ, శుభకరణం. ఎందుకంటే ఒక దినంలో 5 రకాలైన విశేషాలు ఉంటాయి. ఆ 5 రకాల విశేషాలను జ్యోతిశాస్త్రరీత్యా తిథి, వార, నక్షత్రం, యోగం, కరణం అని 5 అంశాలుగా కాలాన్ని విభజిస్తుంది. ఈ 5టిని కలిసి 5 అంగాలు. కాలం అనేటువంటి శరీరానికి 5 అంగాలు. అందుకనే దాన్ని పంచాంగం అని అంటారు. పంచ అంగములతో కూడినది, పంచ విభాగాలతో. అంగం అంటే విభాగం అని అర్థం. ఇక్కడ పంచ విభాగాలతో కూడింది కాబట్టే పంచాంగం. కాబట్టే ఈ పంచాంగ శుద్ధి అంటారు. శుభ్రమైనటువంటి, ఏ విధమైన దోషాలు లేనటువంటి పంచాంగ శుద్ధితో కూడిన దినన్నాడు శుభంగా చేయమంటారు. భగవంతుని ఎదురుగుండా అన్ని శుభదినాలే. అందుకనే ప్రతిదినము జరిగే కళ్యాణం కూడా శుభతిథి, శుభవార, శుభయోగ, శుభనక్షత్ర, శుభకరణాలతో కూడింది. అందుకనే ఏవం గుణ విశేషణ విశిష్టాయాం అని చెప్పుకుంటారు సంకల్పంలో. ఆ విధంగా అదిగో చక్కని ఈ జయవారం అనబడేటువంటి శుభ మంగళవారం నాడు అమ్మవారు తన యొక్క భక్తులందరినీ కూడా ఆశీర్వదిస్తూ పవిత్ర ఘంటానాదాలతో చక్కగా తమ నిత్య తిరుకళ్యాణ విశేషాన్ని, పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి చక్కగా ఆమె విశ్వక్సేన ఆరాధనతో ఆమె ఆరంభిస్తూ ఉన్నారు తమ కార్యాన్ని. అందుకనే ఆ అద్భుతమైనటువంటి విశేషాలను చెబుతూ జ్యోతిశాస్త్రం అంటుంది ఒక మాట. తిథి, వార, నక్షత్రాది శుభాలను గురించి మళ్ళీ మనం చెప్పుకుందాం. అదిగో అమ్మవారు దివ్యమైనటువంటి వేదమంత్ర విశేషాలతో అందుకుంటున్నారు కళ్యాణం. పద్మావతి तेन दिव्येन ब्रह्मणा सर्वगं सपोदमस्नादि सर्वमादर्शनाभावमानेर्य अध्येते ऋषिभिः संहृतकं रसं तस्मै सरस्वती क्षीरकं सप्तमधोदकं पावमाने स्वस्यने सुखायस्वतीः ऋषिभिः संहृतो रसः पावमाने द्विषन्तु नः इमं लोकमथ अमां कामान् समर्थयन्तु नः देवैर्देवैः
समाभृताः आवमाने स्वसेने सुदुर्गाये घृताश्च्युतः ऋषिभिस्संवृतोरसः ब्राह्मणे समर्थकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण भवमान्यः पुनन्तु मा प्राजापत्यं पवित्रं प्राजामगं हिरण्मयं तेन ब्रह्मविदो ओदं विदो ब्रह्म प्रेमहेन्द्रसुनीति सह हवामृतो सोमस्वस्य वरुणः समीच्या यमो राजा प्रवृणाभिपुनातु मा सर्वेदामोर्जयं च पुनातु जातभूर्भुवस्वः दक्षय्यो संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवे स्वस्तिरस्तु नः सर्वांशेभ्यां सन्ना अस्तद्विपदे संचतुष्पदे ॐ शान्ति शान्ति शान्तिः वसून् पादो सः अस्मान् पादो तस्मै नमः वै देवताः एतेषां वसूनाम् अधिपतयः ताभ्यः वै एषः यति वृष्यते यावदीर्घानीति पदो दीर्घानि आदित्यपादधाति दधाति एताभ्यः करोति ब्रह्मवादिनैति ब्रह्मवादिना वदन्ति अग्नौ ग्राम्यान् पशून् प्रेति दधाति सुचारण्यान् अर्पयति दधाति अमृतं वैरण्यम् अमृतेनाय ग्राम्येभ्यः करोति नायनानेनस्ति प्राणयति प्राणा वै प्रथमा स्वयमातृण्येति स्वयम् आतृण्णाव्यानैति वीरा द्वितीया अपारैति पारा तृतीया रोप्रेति अन्याते प्रथमा प्रथमा स्वयमातृण्णापति स्वयम् आतृण्णाम् अवतारेति पादाया प्राणे प्राणेति
अनेन एव प्राणमिति प्राणो सुमिति अर्थयति वेति अन्यात् द्वितीया पदाय व्यानेनेति वि अनेन एव व्यानमिति व्यानो सुमिति अर्थयति वेदे अन्यादो तृतीयाम् उपधाय बाधाय अपानेन च पारेण एव अपानमित्यपानम् समिति अर्थयति इति प्राणयति प्राणैः एवं समिति इन्द्रेभो भुवः सुवा इति स्वयमादन्ना इति स्वयम् आदृण्णाः वेदि दधाति वे वै लोकाः स्वयमादृण्णा इति स्वयम् आदन्ना एतावे खलु वै व्याहृते व्याहृते प्रजापतरते प्रजापतिः प्रेतिदायतो एतावे व्याहृते व्याहृतेभिः स्वयमादन्ना इति स्वयमादन्ना दधातीत्युपदधाति इमानेव लोकापदाय येषु लोकेषु अधिप्रेति जायते प्राणाय व्यानायति मे अनाय वानाय अनाय वाचे गिरस्वदे ध्रुवा श्रीराग्निना वै देवा सुवर्गमितवागम् लोकं हरियागं सन्नो सेनापतितो न शक्नुवन्नते एतादतस्रा स्वयमादन्नादि स्वयम् आदन्नादन्नोतादिक्षो वेदि अदसदातेन सर्वदा चक्षुषेत सर्वदा चक्षुषा स्वर्गमितसुभागं लोकम् आयन्नो यत् चतस्रः स्वयमादन्नादि स्वयम् आदन्नादिक्षो दधातीत्युप दधाति सर्वदा चक्षुषेत सर्वदा चक्षुषः एव ततो अग्निना यजमाना स्वर्गमितसुभागं सुभागं लोकं येति अग्रे याहि विदयेति आक्वता एवारेणो अग्रे भूतं वृणीमहे इति आहुत्वा एव येनं वृणीते अग्निना अग्ने समिति इति आसमिति इन्धे एवारेणो अग्ने वृत्राणि जङ्घनत् इति आसमिद्धैर्धेव अस्मिन् इन्द्रियं ददाति अग्नेः मनामहे इति मरुते वायनं वेदानि वै अह्नां रूपाणि अह्महमित्यनो अहम् एव वायनं जनते अवेदि अह्नां रूपाणि रुन्धे ब्रह्मवादने ब्रह्मवादना वदन्ति कस्मात् सत्यात् यातयां नीरिति याता अन्याः इष्टकाः यातयां नीर्जयातायां लोकं प्रणेति लोकं प्रणयति ऐन्द्राग्ने इन्द्र अग्नेः इति ब्रूयात् इन्द्राग्ने इन्द्राग्ने च हि देवानां बृहस्पति च यातयामान इत्ययातायामानानुचरवती भवति त्वाय अनुष्टुभेत्यनो शुभा लोकं प्रणेति लोकं प्राणयति तस्मात् प्राणयति सर्वाणि अङ्गानि अन्विते चरति ताः इति सूदादोहसा इति आह परुषि परुषेति परुषि परुषि रसः सोमं क्रीणन्ति वृष्णयः इति आह अन्नं वै वृष्णि अन्नं एव अवेति रुन्धे अर्कः वै अर्कः अन्नौ एव अवेति रुन्धे जन्मन्ने देवानां वृषः त्रिषु येति रोचने दिवः इति आयुमान् एव अस्मै लोकान् या वैष्टकानां प्रतिष्ठामिति प्रतिष्ठां वेद प्रतीति एव तिष्ठति तया देवतया अङ्गिरस्वते ध्रुवा सीता इति आह एषा वैष्टकानां प्रतिष्ठति यः एवं वेद प्रतीति एव तिष्ठति सुभागाय वै एषा लोकाय जीयते यद् अग्निः वज्रः यद् अग्नौ एकादशिने विनुयात् वज्रेण येनं स्वर्गादिति सुभागात् लोकात् अन्तः दध्याते
स्वरभिर्धिस्वरोभि वसो न भीति अर्थयते एकयोपमित्येकयोपं विनोति न येनं स्वर्गाद लोकाद अन्तर्दधातीत्यन्तः दधाति स्वरभिर्धिस्वरोभिः वसो न भीति अर्थयति भीति वै एषः इन्द्रियेण वीर्येण अधिक्रामतीत्यधिक्रामति ऐन्द्रियार्चा आक्रमणमिर्जा आक्रमणं प्रदिति इष्टकाम् उपेति दध्यात् न इन्द्रियेण वीर्येण वीति रज्यते रुद्रः वै एषः यत् अग्निः तस्य तिस्रः सरव्याः प्रतीति दृश्ये अनोति ताभ्यः वै एति पृच्छते या अग्निं चिनोते अग्निं चित्वा तिसृधन्वामिति तिसृधन्वायाजितं ब्राह्मणाय दद्यात् एवानवः करोति अथो इति गृह्णीते यत् ते रुद्रा पुरः तत् वातः ते रुद्रा संवत्सरेण संवत्सरेण नमः करोमि यत् ते रुद्रा दक्षिणाधनोः तत् वातः तस्मै ते रुद्रा परिवत्सरेणेति परिवत्सरेण नमः यत् ते रुद्रा पश्चात् धनोः तत् वातः वातु ते तस्मै ते रुद्रा इषावत्सरेण नमः यत् ते रुद्रा उत्तरादित्युत्तराद् धनोः तत् वातः वातु ते तस्मै रुद्रा इदवत्सरेणेति वत्सरेण यत् ते रुद्रा उपरि धनोः तत् वातः वातु ते तस्मै ते रुद्रा वत्सरेण नमः करोमि रुद्रा यद् अग्निः सह यथा जाग्रः क्रुद्धः तिष्ठति एवं वै तर्हि सञ्चितमिति संचितम् एतैः तिष्ठते नमस्कारैरिति नमः कारैः ये अग्नयः पुरेशाः प्रविष्टा इति प्रविष्टाः पृथिवीम् अनुदेशान्तम् असि उत्तमैत्युत्तमः प्रति न जीवतवे अग्ने मनसा आपं त्वा अग्ने तपसा अग्ने दीक्षया अग्ने वसद्भिरित्युपसद्भिः आपं त्वा अग्ने दीक्षया आपं त्वा अग्ने दक्षिणाभिः अग्ने अवप्रथेनेत्यवप्रथेन आपं त्वा अग्ने वसया आपं त्वा अग्ने कालेन इति आह येषा वै अग्नेः आप्तिः तया एव येनम् आप्नोति गायत्रेण पुरस्ताद् प्राणमिति प्राणम् एव अस्मिन् ददाति बृहद्रथन्तराभ्यामिति बृहदे पक्षौ ओजः एव अस्मिन् ददाति ऋतुस्था यज्ञेन पुच्छौ ऋतुषु एव तिष्ठति पृष्ठैः उपेति तिष्ठते तेजः वै पृष्ठानि तेजः एव अस्मिन् ददाति प्रजापतिरिति अग्निम् असृजता सः अस्मात् सृष्टः पराङ् ऐतं वारवन्ति येनेति वारयता तत् वारवन्ति यस्येति वारवन्ति यस्य वारवन्ति त्वं शैतेन शेति अकुरुता तत् शैतस्य शैतत्वमिति शैतत्वं यत् वारवन्ति येनेति वारवन्ति येन उपतिष्ठते इत्युपतिष्ठते वारयते एव येनम् शैतेन प्रजापतेर्हृदयेन प्रति उपेति तिष्ठते प्रेमाणम् एव अस्या गच्छति प्राच्यात् दिशा साधयामि गायत्रेण अग्निना देवतया अग्नेः शीर्ष्णा अग्नेः शिरः उपेति दक्षिणया त्वा दिशा साधयामि त्रैष्टुभेन छन्दसा इन्द्रेण देवतया
अग्नेः पक्षम् उपेति दधामि प्रतीच्यात्वा दिशा साधयामि जागतेन छन्दसा सवित्रा अग्नेः पुच्छेन अग्नेः पुच्छम् उपेति दधामि उदीच्यात्वा दिशा साधयामि अनुष्टुभेनेत्यानुष्टुभेन मित्रा वरुणाभ्यामिति मित्रा वरुणाभ्याम् अग्नेः पक्षेण अग्नेः पक्षम् उपेति दधामि ऊर्ध्वयात्वा दिशा साधयामि पावेन बृहस्पतिना देवतया अग्नेः पृष्ठेन अग्नेः पृष्ठम् उपेति दधामि अपात्मानमित्यप आत्मानम् अग्नेः चिनुते अपात्मेत्यप आत्मा अमुष्मिन्ने लोके भवति सात्मानमिति सा आत्मानं चिनुते सात्मेति सा आत्मा अमुष्मिन्ने लोके भवति आत्मेष्टका इत्यात्मा इष्टकाः उपेति अग्नेः आत्मा सात्मानमिति सा आत्मानं अग्नेः चिनुते सात्मेति सा आत्मा अमुष्मिन्ने लोके भवति यः एवं वेद अग्नेयाते इषु युवानामतया नः मृडतस्याः ते नमः तस्याः ते उपेति जीवन्तः अग्ने दुद्रागक्ष्यागिगं शिलावन्याजाते इषुः नामदया नः मृडतस्याः ते नमः तस्याः ते उपेति भूयास्मा पञ्च वै एते अग्नयः यत् चिदयः उदधिरित्युदधिः एवं प्रथमः रुद्रः तृतीयः किगंशिलः चतुर्थावन्यः पञ्चमः तेभ्यः यत् आहुतिरित्याहुतिः न जुहुयात् यजमानं च प्रेतिरहेयो यत् यदाः आहुतिरित्याहुतिः जुहोति भागधेयेन एव येनाने समयति न आर्तिरच्छति अध्वर्योः न यजमानः भाग मे आसन्नेन सोः प्राणैति चक्षुः चक्षुः कर्णयोः श्रोत्रं बाहुवोः ऊर्वोः वोजः विश्वानि अङ्गानि तनोः मे सह नमः ते अस्तु माहिगंसे अवेदि तस्मात् प्राणानि प्राणाः क्रामन्ति यः अग्ने चिन्वन्ने अधिक्रामतीत्यधिक्रामति वाक् मे आसन्नेन सह प्राणैति प्राणानिति प्राणानि एव आत्मन्ने धत्ते यः रुद्रः अग्नौ यः ओषधीषु यः रुद्रः विश्वा भुवना आविवेश तस्मै रुद्राय नमः अस्तु भागाः अन्ये रुद्रावेद्भागा इति हविः भागाः अन्ये सतरुद्रेयमिति सदा रुद्रेयं रुद्रं चरं एतेन यजुषा चरमायाम् इष्टकायां नीति दध्यात् भागधेयेनेति भागाधेयेन एव समयते तस्य तु वै सतरुद्रेयमिति सदा रुद्रेयं एतद् अग्नौ क्रियते इति रुद्रैः पुरस्तात् पान्तो पितरा त्वा यमराजान इति यम राजानः पितृभिरिति पितृभिः दक्षिणतः पान्तो आदित्याः विश्वे देवैः पश्चात् पान्तो मारुतः मरुद्भिरिति मरुतुभिः उत्तरतः पातु देवाः इन्द्रज्येष्ठा इति इन्द्रज्येष्ठाः अधस्तात् च उपरिष्टात् च पान्तु न वै एतेन भूतः न मेध्यः न प्रोक्षित इति प्रावक्षितो यत् येनम् अतः
प्राचीनं प्रोक्षतीति प्रोक्षति यत् सञ्चितमिति संचितम् आज्येन प्रोक्षतीति प्रोक्षति तेन तेन प्रोक्षित इति प्रोक्षितः नाम असि प्राचेदिक तस्याः ते अग्निः अधिपतिरित्यधिपतिः असितः रक्षितायाः च गोप्ता ताभ्यां नः मृडयतां तेयं कृष्णाया च नः द्वेष्टितं जम्भे दधामि ओजस्वी नामासि दक्षिणादिके इंद्राधिपतिरित्यधिपतिः प्रदाको प्राचीनामासि प्रतीचेदिक तस्यात् सोमाधिपतिरित्यधिपतिः स्वजैति स्वजामित्यवसवानामासि दिक तस्यात् ते वरुणः अधिपतिरित्यधिपतिः तिरश्चराचरिति तिरश्चराजिः अधिपत्रे नामासि बृहति दिक् तस्याः ते बृहस्पतिरित्यधिपतिः श्रुत्रावसने नामासि यं दिक् तस्याः ते यमाधिपतिरित्यधिपतिः कल्माषग्रीवः रक्षिताया च अधिपतिरित्यधिपतिः या च गोप्ता ताभ्यां नमः प्रणयतां देयं द्विष्महाया च नः द्वेष्टितं वां जम्भे दधामि देवताग्निं चिदं रक्षन्ति साक्षाहुतिरित्याहुतेन अध्वर्यं च यजमानं च ध्यायेयुः यत् यथाहुतिर्जाहुतिः जुहोति भागधेयेनेति भागधेयेन समयति न आर्तिं यते रक्षते अध्वर्यो न यजमानः हेतया नाम तेषां वः अग्निः वः ईशवः सलिला निलिम्बा इति निलिम्बाः नाम वः दक्षिणा गृहा पितरा वः ईशवः सगरा वज्रिणः नाम स तेषां वः पश्चात् स्वप्नः वः ईशवः गह्वरा अवस्थावान इत्यवस्थावानः नाम तेषां वः उत्तरादित्यदुत्तराद् गृहाः वः ईशवः समुद्राधिपतय इत्यधिपतयः नाम स तेषां वः उपरि वः ईशवः अवस्वान् ग्रव्याः नाम स पार्थिवाः गृहाः अन्नौ निमिषः नामं देव्या वः नमः ते नः मृडयता तेयं विश्वाया च नः द्वेष्टितं वः जम्भे दधामि हुताद इति हुत अधः वै अन्ये देवा हुत अधः अन्ये ताने अग्निचिदित्यग्निचित् एव उभयान् प्रीणाति दध्ना मधुमिश्रेणेति मधु एताः आहुतिरित्याहुतिः जुहोति भागधेयेनेति भागधेयेन एव प्रीणाति अथो इति खलु आहो इत्यगा वै देवा आहुताद इत्याहुत अधः इति अनुपरिक्राममित्यनुपरिक्रामं जुहोति परिक्रामं जुहोति अपरिवर्गं एव येनान् प्रीणाति इमौ स्तनं धया अपां प्रप्यातमिति प्राप्यातम् अग्ने शरीरस्व मधुमन्तमिति मधुमन्तं पूर्वा समुद्रयं सदनं एते विशस्वाया वै अग्ने प्रयुज्यते प्रायुज्य न मुञ्चते दिवे मुञ्चते अश्वः युक्तः हवे मध्यमानयुज्यवे
मुच्यमानः परा भवतीति परा भवति एव अस्य अग्निः परेति भवति तं परा भवन्तमिति परा भवन्तं यजमानः भवति सा अग्निं भवति मम स्तनम् ऊर्ध्वस्वन्दम् इति आज्यस्य पूर्णां सृजं जुहोति एषः वै अग्नेः मोकैति विमोकः विमुच्यते अस्मै अन्नम् अपीति दधाति तस्मात् आहुः या च एवं वेद या च न सुधायमिति सुधायं हा वै वाजे सुहितैति सुहितः दधाति इति वाजितम् एव तत् प्रीणाति सहायेनं प्रीतः वसीयान् भवति शुकरः वरुणाय राज्ञे कृष्णः यमाय राज्ञे ऋष्यः राज्ञे शार्दूलाय राज्ञे गौरः पुरुषराजायेति पुरुषः क्षिप्रसेनस्येति क्षिप्रसेनस्य नीलङ्गो कृमिः सोमस्य राज्ञः कुरुङ्गः सिन्धोः हिमावतः अस्ति मयो प्राजापत्यैति प्राजापत्यः ऊलादे धातुः पुरुषवागिति पुरुषवाग् सरस्वते सुखा श्वेता पुरुषवागिति पुरुषवाग् नकुला सकादे पौष्णाः क्रौञ्चः अपां नप्रे आक्रामकरः कुलिकयाते अकूपरस्य वाचे पैकराजैति पैकराज भगाया कुशीतकाति वासादर्विदाते वायव्यादिक्यैति चक्रवाकः बलाय चक्रः सुजया सयण्डकाते मैत्राः असितः मन्यवे स्वजयति स्वाजा कुम्भेन सैति कुम्भीन सा पुष्करसा सैति पुष्करसादः लोहिता हिरिति लोहिता अहिते इति प्रतिसृद्गायै वासा पुरुषमृग इति पुरुषमृगः गोधा कालकादार्वाघाट इति दारो आघाताते वनस्पतीनां कृष्णः रात्र्यै पिकः नीलशीर्ष्णीति नीलशीर्ष्णीते अर्यम्णे धातुः कत्कटः बलाकारश्यः मयूरः सेनः ते गन्धर्वाणां वसूनां रुद्राणां तित्तिरिः कुण्डुनाचे गोलत्तिकाताः अप्सरसाम् अरण्याय सोमरः वृषतः वैश्वदेवैति वैश्वदेवः पित्वः कसाते अनुमत्य इत्यनुमत्यै अर्धमासानामित्यर्थमासानां मासां कश्यपः क्वयि कुटरुः दात्यौहः ते श्रीवाल्यै बृहस्पतये सित्पुटः भौमी बान्द्रः कषः मान्सीलवः ते पितॄणां ऋतूनां सहका संवत्सरायेति वत्सराय लोपाः कपोतः उलोकः शशः ते नैरृता इति नैः ऋताः कृकवागुः सावित्रः रुरुः रौद्रः कृकलाशः शकुनिः पिप्पकाते शरव्यायै हरिणः मारुतः ब्रह्मणे शार्गः तरक्षो स्वाचतुरक्ष इति चतुः अक्षः गर्दभः इतरजनानामिति इतरजनानाम् अग्नये धूक्ष्णा मत्रोः प्लवः ते अपाम् आदित्ये हगंससा चिरिति हगंससाचिः इन्द्राग्न्यै कीर्षा गृध्रः सितिकक्षेति सितिकक्षे वार्त्राणसः ते दिव्याः ये दिव्या वा
शिव्या स्वामिदिति स्वामिदे सुपर्ण इति सुपन्नः पार्जन्यः गुंसावृकः वृषदगुंसः ते अपामुद्रः अर्यम्ने रौपासः सिगमः नकुलः व्याघ्रः ते महेन्द्रायेति महा इंद्राय कामाय परस्वान् ग्रीव इति कृष्ण ग्रीवः सरस्वती मेषी बभ्रुः सौम्यः पौष्णः श्यामः पृष्ठ इति सति पृष्ठः भारस्वत्या शिल्पः वैश्वदेव इति वैश्वदेवः ऐन्द्रः अरुणः मारुतः कल्मषः ऐन्द्राग्न इत्यैन्द्र अग्नः संहित इति संहितः अधो राम इत्यधः रामः सावित्रः वारुणः पीत्वः ఓం దివ్యకాళాత్మికరూపిణ్యై నమో నమః. అదిగో మాతృమూర్తి పద్మావతి చక్కగా తమ యొక్క నిత్య తిరు కళ్యాణ విశేషాన్ని నిర్వహించుకుంటూ శాస్త్ర మర్యాదానుసారం చక్కగా కైంకర్య పనులు అందిస్తున్నటువంటి అన్ని విధాలైనటువంటి వధూవర పూజాత్మకమైనటువంటి విశేషాలను స్వీకరిస్తూ ఉన్నారు. చతుర్దశ మహాలోక శరీరాం భక్తవత్సలాం ఆ బ్రహ్మస్తంభ పర్యంతం ప్రోతాం చిచ్చక్తిమాశ్రయే. ఆశ్చర్యం ఏమంటే జీవితాలను గడుపుతున్నాము అని మనం అనుకున్నా గడుపుతున్నటువంటి జీవితానికి ఆధారం శక్తి. శక్తి లేకపోతే అసలు జీవితం అనే మాటకే అర్థం లేదు. విశ్వమంతా కూడా శక్తిమయం. ఆ శక్తి దగ్గరికి వచ్చి గూడు గడితే ఫిజికల్ మ్యాటర్గా మారితే అలా మారిన దాని మీద మనం భూమి అనే పేరుతో ఉన్న దాని మీద భూమి, నీరు, నిప్పు, గాలి, ఆకాశం అనే 5 ఎలిమెంట్స్తో తయారైనటువంటి ఒక కేస్. ఆ కేసునే కోశం అంటారు. దాంట్లో పంచకోశాల లోపల నేను అనుభవిస్తున్నాను ఈ ప్రపంచాన్ని, విశ్వాన్ని అనుకున్నవాడు వచ్చి కూర్చుంటున్నాడు. అటువంటి వాడిని సహకరించేటువంటి ఆ దివ్యమూర్తి अंजहि अनड्वाने अधोराभाविजता रामो सावित्रौ पौष्णौ रजतनाभि इति रजतानाभि वैश्वदेवाविति वैश्वदेवौ पिशङ्गौ तोपरौ मारुतः कल्माषः आग्नेयः कृष्णः अजा सरस्वती मेषी वारुणः कृष्णः एकशितिपादित्येकशितिपात् पेत्वः हिरण्यवर्णा इति हिरण्यवर्णः सुजयः पावकाः यासु जातः कश्यपः यासु इन्द्रः गर्भं दधिरे विरूपा इति विरूपाः दानः आपः संस्योनाः भवन्तु यासां राजा वरुणः याति मध्ये ऋते अवपश्यन्नित्यवपश्यन् जनानां मधुश्रुत इति मधुश्रुतः सुजयः पावकाः दाः नः आपः संस्योनाः भवन्तु यासां देवाः दिवि भक्षं याः अन्तरिक्षे बहुधेति बहुधा भवन्ति याः पृथिवीं पयसा वन्दन्ति शुक्राः नः आपः संस्योनाः भवन्तु शिवेन मा चक्षुषा पश्यता आपः शिवया तनुवा उवेति स्पृशता त्वचं मे सर्वारो अग्नेन चक्षु सदा मयि वर्चः बलं ओजहानीति धत्तायतः सम्प्रयतिरिति सम्प्रयतिः औ अनदता हते तस्मादे नामस्थता वः नामानि सिन्धवः यत् प्रेषिता इति प्रायिषितः वरुणेन ताः शिभं समवल्गतेति सम् अवल्गता तद् आप्नोत् इन्द्रः वहायति तस्मात् अन्विति स्थना अपगाममित्यपगामं सिन्धमानाः विवरता वहाहिकम् इन्द्रः शक्तिभिरिति शक्तिभिः देवीः तस्मात् नाम वहाहितम् एकः
देवः अवेति अधिष्ठते छन्दमानाः यथा वसमिति यथा उदिति आनिषुः महीः इति तस्मात् उदकम् उच्यते भद्राः घृतम् इत् आपः आसो अग्नि सोमावित्यग्नि सोमो बिभ्रति आपः इत् ताः मधुपृचामिति मधुपृचाम् अरङ्गमैत्यरङ्गमः येति महाप्राणेनेति अनेन सह वर्चसा गन्धयात् इति पश्यामि उत शृणोमि येति महाघोषः वाग्नः आसां मन्ये भेजानः मृतस्य तर्हि हिरण्यवर्णा इति हिरण्यवर्णाः अध्रुवं यदा वः आपः हि समयो भुव इति मयः भुवः ताः नः ऊर्जे ददातनामहे रणाय चक्षसे शिवतम इति शिवतमः रसः तस्य भाजयता इह नः उशतीः इव मातरः परं गमावः यस्य क्षयाय जन्मथा आवः जनयथा च नः दिवि श्रयस्व अन्तरिक्षे तदस्व पृथिव्या समिति भव ब्रह्मवर्चसमिति ब्रह्मा असि ब्रह्मवर्चसा येति ब्रह्मा वर्चसा यात्वा तदेव राजसूयमिति राजासूयं यते येते ग्रहाः सवः अग्निः वरुणसव इति वरुणसवः राजसूयमिति राजा सूयम् अग्निसव इत्यग्निसवः चित्यः ताभ्याम् एव सूयते अथो इति उभौ एव लोकौ अभीति जयति यः च राजसूयेनेति राजासूयेन ईशानस्य यः च अग्निचित इत्यग्निचितः आपः आपः वै अग्नेः भ्रातृव्याः यत् अपः अग्नेः अधस्तात् उपदधातीत्युपदधाति भ्रातृव्या विभूत्या अभिभूत्यै भवति आत्मना अपरेति अस्य भ्रातृव्यः भवति अमृतं वै आवः आद अद्भिरिच्यतेभिः अवतान्तमित्यवतान्तम् अभीति न आर्तिं येति रक्षति सर्वम् आयुः येति यस्य एताः उपधीयन्त इत्युपधीयन्ते यः येनाः एवं वेद अन्नं वै आपः पशवः आपः अन्नं अन्नादैत्यन्नादः पशुमानिति पशु भवति यस्य एताः उपधीयन्त इत्युपधीयन्ते यः ऊच येनाः एवं वेद द्वादश भवन्ति द्वादश मासाः संवत्सर इति संवत्सरः संवत्सरेणेति संवत्सरेण एव अस्मै अन्नम् अवेति रुन्धे पात्राणि भवन्ति पात्रे वै अन्नम् अद्यते स योनिति स योनि एव अन्नम् अवेति रुन्धे येति द्वादशात् पुरुषात् अन्नम् अत्ति असो इति पात्रात् न छिद्यते यस्य एताः उपधीयन्त इत्युपधीयन्ते यः ऊच येनाः एवं वेद कुम्भाः च कुम्भीः च मिथुनानि भवन्ति मिथुनस्य प्रजात्या इति चाच्यै प्रेति प्रजयेति प्रजया पशुभिरिति पशुभिः मिथुनैः जायते यस्य उपधीयन्त इत्युपधीयन्ते यः ऊच येनाः एवं वेद सुतो वै अग्निः सह अध्वर्यं यजमानं प्रजा इति प्रजाः सुचा अर्पयति यत् अपदधातीत्युपदधाति सुचौ एव अस्य समयति न आर्तिं येति अध्वर्यो न यजमानः साम्यन्ते प्रजाः उपधीयन्त इत्युपधीयन्ते अपां वै एतानि हृदयानि यत् एताः यत् एताः अपः उपदधातीत्युपदधाति दिव्याभिः समिति सजते वर्षुकः पर्जन्यः भवति या वै एता
आसाम् आयतनमित्यायतन वेद आयतनवानित्यायतन वाने भवति कल्पते अस्मै अनुसीतमित्यनुसीतम् उपेति दधाति एतत् वै आसाम् आयतनमित्यायतनं येषा क्लृप्तिः यः एवं वेद आयतनवानित्यायतन वाने भवति कल्पते अस्मै द्वन्द्वमिति द्वम् त्वम् अन्याः उपेति दधाति चतस्रः वैष्टकाः एततो खलु वै साक्षादिति स अक्षात् अन्नो यत् एषः चरुः यत् एतम् चरम् उपदधाति ददाति साक्षादिति स अक्षात् एव अन्नम् अवेति रुन्धे मध्यतः उपेति मध्यतः एव अस्मै अन्नम् ददाति तस्मात् मध्यतः अन्नम् अद्यते भारस्पत्या भवति ब्रह्मा वै देवानां बृहस्पते ब्रह्मणा एव अस्मै अन्नम् अवेति रुन्धे ब्रह्मवर्चसमिति असे ब्रह्मवर्चसा येति ब्रह्मा वर्चसाय त्वा इति तेजस्वी ब्रह्मवर्चसेति ब्रह्मा वर्चसे भवति यस्य उपधीयते येनमो एवं वेद भूतेष्टका इति भूता इष्टकाः उपेति दधाति अत्रात्रेत्यत्र अत्र वै मृत्युः जायते यत्र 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 एव मृत्युः जायते तदा एव येनोऽवेति यजते तस्मादग्निचिदे सर्वम् आयुर्वेदे सर्वे अस्य मृत्यवः अवेष्टा इत्यव इष्टाः तस्मात् अग्निचिदित्यग्निचित् न अभिचरितव इत्यभिचरित वै प्रत्यक् येनम् अभिचारयित्यभि शृणुते श्रूयते वै येषाय अग्निं शृणुते स्वामेतानि हविगुंसि भवन्ति एतावन्ता वै देवानां सवाः ते सवामेवते यच्छन्ति ते नमो सुवन्ते सवा अग्निः राजसोऽयमिति राजसोऽयं ब्रह्मसवैति ब्रह्मा सवा चित्यः देवस्य त्वा सविदो प्रसवैति प्रसवे इति सवित्र प्रसोतः येनं ब्रह्मणा देवताभिः सिञ्चति अन्नस्यान्नस्येत्यन्नस्य अन्नस्य अवेति सिञ्चते अन्नस्यान्नस्येत्यन्नस्य अन्नस्य रुद्धे पुरस्तात् प्रत्यञ्चम् अभेति सिञ्चते पुरस्तात् शीर्षतः अभेति सिञ्चते शीर्षतः हि अन्नम् अद्यते मुखात् अन्वस्रावयतीत्यनो अवस्रावयति संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लप्तं क्लप्तं श्रेयोपसीयत्सम्भूतं भूतं क्षेत्रक्षेत्रभान् सम्भान् स्वानातभग्यस्तपल्नभितपल्ने रोचमान शोभमान कल्याणः ఏమమ్మ అలమేల్ మంగ నాచారమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ
అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ పోయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ తమ్మి ఇంట నలరు కొమ్మ నీరిలోన తల్లడించి నీకే తల వంచి నీరి కింద పులకించి నీరమణుండు నీరిలోన తల్లడించి నీకే తల వంచి నీరి కింద పులకించి నీరమణుండు గోరికొన చెమరించి కోపమే పచరించి గోరికొన చెమరించి కోపమే పచరించి సారెకు నీ అలుకయిటే సాలించవమ్మ గోరికొన చెమరించి కోపమే పచరించి సారెకు నీ అలుకయిటే సాలించవమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ పోయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ తమ్మి ఇంట నలరు కొమ్మ నీకుగానే చెయ్యి చాచి నిండా కోపము రేచి మేకొని నీ విరగాన మేను వెంచి నీకుగానే చెయ్యి చాచి నిండా కోపము రేచి మేకొని నీ విరగాన మేను వెంచి ఈ కడాకడి సతుల హృదయమే పెరరేచి ఈ కడాకడి సతుల హృదయమే పెరరేచి ఆకు మడిచియనైన ఆనతీయవమ్మ ఈ కడాకడి సతుల హృదయమే పెరరేచి ఆకు మడిచియనైన ఆనతీయవమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ పోయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ తమ్మి ఇంట నలరు కొమ్మ చక్కదనములె పెంచి సకలము గాదలంచి నికపు వెంకటేశుడు నీకే పొంచి నీ చక్కదనములె పెంచి సకలము గాదలంచి నికపు వెంకటేశుడు నీకే పొంచి నీ మక్కువతో అలమేల్ మంగ నాంచారమ్మ మక్కువతో అలమేల్ మంగ నాంచారమ్మ అక్కున నాతని నీటే అలరించవమ్మ మక్కువతో అలమేల్ మంగ నాంచారమ్మ అక్కున నాతని నీటే అలరించవమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ పోయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ
एषा वै अग्नेः समः तेनायैवायेनम् अभीति सिञ्चति बृहस्पतेः साम्राज्येनेति साम्राज्येनाभीति सिञ्चामि इति आह ब्रह्मा वै देवानां बृहस्पतिः ब्रह्मणा एवायेनम् अभीति सिञ्चति इन्द्रस्य स्वाहा साम्राज्येनेति साम्राज्येन अभीति सिञ्चामि इति आह इन्द्रियम् एव अस्मिन् उपरिष्टात् दधाति यतत् वै राजसो यस्येति राजसो यस्य रूपम् यः एवं विद्वान् अग्रें चनुते उभौ एव लोकौ अभीति जयति यः च राजसूयेनेति राजसूयेनायि जानस्य यः च अग्निचिद इत्यग्निचिदः इन्द्रस्य सुषुवाणस्य दशधेति दश धा इन्द्रियं वीर्यं वरेति अवदत् तत् देवाः सौद्रामण्यं समिति अभरण्ये सूयते वै एषः यः अग्निं चिनोते अग्निं चित्वा सौद्रामण्या यजेत इन्द्रियम् एव वीर्यं संवृज्येत संवृज्य आत्मन् धत्ते सजोरिति साजोः अब्दः अयावभिरित्ययावाभिः सजोरिति साजोः उषारुणिभिः सजोरिति साजोः सूर्यः एतसेना सजोषाविति साजोषौ अश्विना दगंसोभिरिति दगंसः भिः सजोरिति साजोः अग्निः वैश्वानरः इडाभिः कृतेन स्वाहा संवत्सर इति संवत्सरः वै अब्दः मासाः यावाः उषाः अरुणी सूर्यः अश्विना संवत्सर इति संवत्सरः अग्निः वैश्वानरः पशवः घृतं संवत्सरमिति संवत्सरम् पशवः अनुप्रेति जायन्ते संवत्सरेणेति संवत्सरेण एव अस्मै पशून् प्रेति जनयति दर्भस्तम्भ इति दर्भ स्तम्भे जुहोति यत् पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा చుండినను చూచి నీకేలాలోగను అలమేలు మంగను నేనైతే నైతిగాక నిలుచుండినను చూచి నీకేలాలోగను వలచిన దానవు చేరి విన్నవిల్చవే సిగ్గువడని కేటికి చీరు మూరుగా వలచిన దానవు వేరు లేకపటి నుండి వేళగాచుకున్న దానవు నేరుపుతో నన్ను చూచి నీ వేళలోగేవు వేరు లేకపటి నుండి వేళగాచుకున్న దానవు నేరుపుతో నన్ను చూచి నీ వేళలోగేవు అలమేలు మంగను నేనైతే నైతిగాక నిలుచుండి నన్ను
చూచి నీకేలాలోగను ఎనసి కాగిలించవే ఏ కదగని కేటికి పనిబడి ఎట్టే
నమో వెంకటేశాయ. ఓం నమో